यमनियमाद्यंगयुतेर् योगैर्यत्पादपंकजं द्रष्टुं प्रयतन्ति मुनिवर्यास्तमहं प्रणमामि चंद्रचूडालम्। यमगर्वभञ्जनचणं नमतां सर्वेष्टदानधौरेयं शमदमसाधनसंपल्लभ्यं प्रणमामि चंद्रचूडालम्। यं द्रोणबिल्वमुख्यैः पूजयतां त्वारिमत्तमातङ्गाः कण्ठीलसन्ति विद्यास्तमहं प्रणमामि चंद्रचूडालम्। नलिनभवपद्मनेत्रप्रमुखामर सेव्यमानपदपद्मं नतजन विद्यादान प्रवणं प्रणमामि चंद्रचूडालम्। नुतिभिर्देववराणा मुखरीकृत मंदिरद्वारं स्तुतमदिमवाक्तिभिः सततं प्रणमामि चंद्रचूडालम्। जन्तोस्तव पादपूजनकरणात् करपद्मगाः पुमर्था स्युः मुरहर पूजितपादं तमहं प्रणमामि चंद्रचूडालम्। चेतसि चिन्तयतां यत्पदपद्मं सत्वरं वक्त्रा निस्सरति वात्सुधामातमहं प्रणमामि चंद्रचूडालम्। नम्राज्ञानतमस्तति दूरीकरणाय नेत्रलक्ष्माद्यः धत्तेऽग्निचन्द्रसूर्यांस्तमहं प्रणमामि चंद्रचूडालम्। अष्टकमे तत्पठतां स्पष्टतरं कष्टनाशनं पुंसां अष्टददातिः सिद्धिरिष्टसमष्टिश्च चंद्रचूडालः। श्रीगणेशाय नमः। यमनियमाद्यंगयुतेर् योगैर्यत्पादपंकजं द्रष्टुं प्रयतन्ति मुनिवर्यास्तमहं प्रणमामि चंद्रचूडालम्। यमगर्वभञ्जनचणं नमतां सर्वेष्टदानधौरेयं शमदमसाधनसंपल्लभ्यं प्रणमामि चंद्रचूडालम्। यं द्रोणबिल्वमुख्यैः पूजयतां त्वारिमत्तमातङ्गाः कण्ठीलसन्ति विद्यास्तमहं प्रणमामि चंद्रचूडालम्। नलिनभवपद्मनेत्रप्रमुखामर सेव्यमानपदपद्मं नतजनविद्यादानप्रवणं प्रणमामि चंद्रचूडालम्। नुतिभिर्देववराणा मुखरीकृत मंदिरद्वारं स्तुतमदिमवाक्तिभिः सततं प्रणमामि चंद्रचूडालम्। जन्तोस्तव पादपूजनकरणात् करपद्मगाः पुमर्था स्युः मुरहर पूजितपादं तमहं प्रणमामि चंद्रचूडालम्। चेतसि चिन्तयतां यत्पदपद्मं सत्वरं वक्त्रा निस्सरति वात्सुधामातमहं प्रणमामि चंद्रचूडालम्। नम्राज्ञानतमस्तति दूरीकरणाय नेत्रलक्ष्माद्यः धत्तेऽग्निचन्द्रसूर्यांस्तमहं प्रणमामि चंद्रचूडालम्।
अष्टकमेतत् पठतां स्पष्टतरं कष्टनाशनं पुंसा अष्टददातिः सिद्धिरिष्टसमष्टिश्च चन्द्रचूडालः। श्रीगणेशाय नमः। यमनियमाद्यङ्गयुतैर्योगैर्यत्पादपङ्कजं द्रष्टुं प्रयतन्ति मुनिवर्यास्तमहं प्रणमामि चन्द्रचूडालम्। यमगर्वभञ्जनचणं नमतां सर्वेष्टदानधौरेयं शमदमसाधनसम्पल्लभ्यं प्रणमामि चन्द्रचूडालम्। यं द्रोणबिल्वमुख्यैः पूजयतां द्वारिमत्तमातङ्गाः कण्ठीलसन्ति विद्यास्तमहं प्रणमामि चन्द्रचूडालम्। नलिनभवपद्मनेत्रप्रमुखामर सेव्यमानपदपद्मं नतजनविद्यादानप्रवणं प्रणमामि चन्द्रचूडालम्। नुतिभिर्देववराणा मुखरीकृतमन्दिरद्वारं स्तुतमदिमवाक्तिभिः सततं प्रणमामि चन्द्रचूडालम्। जन्तोस्तव पादपूजनकरणात् करपद्मगाः पुमर्था स्युः मुरहरपूजितपादं तमहं प्रणमामि चन्द्रचूडालम्। चेतसि चिन्तयतां यत्पदपद्मं सत्वरं वक्त्रा निःसरति वात्सुधामातमहं प्रणमामि चन्द्रचूडालम्। नम्राज्ञानतमस्तति दूरीकरणाय नेत्रलक्ष्माद्यः धत्तेऽग्निचन्द्रसूर्यांस्तमहं प्रणमामि चन्द्रचूडालम्। अष्टकमेतत् पठतां स्पष्टतरं कष्टनाशनं पुंसा अष्टददातिः सिद्धिरिष्टसमष्टिश्च चन्द्रचूडालः। श्रीगणेशाय नमः। यमनियमाद्यङ्गयुतैर्योगैर्यत्पादपङ्कजं द्रष्टुं प्रयतन्ति मुनिवर्यास्तमहं प्रणमामि चन्द्रचूडालम्। यमगर्वभञ्जनचणं नमतां सर्वेष्टदानधौरेयं शमदमसाधनसम्पल्लभ्यं प्रणमामि चन्द्रचूडालम्। यं द्रोणबिल्वमुख्यैः पूजयतां द्वारिमत्तमातङ्गाः कण्ठीलसन्ति विद्यास्तमहं प्रणमामि चन्द्रचूडालम्। नलिनभवपद्मनेत्रप्रमुखामर सेव्यमानपदपद्मं नतजनविद्यादानप्रवणं प्रणमामि चन्द्रचूडालम्। नुतिभिर्देववराणा मुखरीकृतमन्दिरद्वारं स्तुतमदिमवाक्तिभिः सततं प्रणमामि चन्द्रचूडालम्। जन्तोस्तव पादपूजनकरणात् करपद्मगाः पुमर्था स्युः मुरहरपूजितपादं तमहं प्रणमामि चन्द्रचूडालम्। चेतसि चिन्तयतां यत्पदपद्मं सत्वरं वक्त्रा
निःसरति वात्सुधामातमहं प्रणमामि चंद्रचूडालम्। नम्राज्ञानतमस्तति दूरीकरणाय नेत्रलक्ष्माद्यः धत्तेऽग्निचन्द्रसूर्यांस्तमहं प्रणमामि चंद्रचूडालम्। अष्टकमेतत्पठतां स्पष्टतरं कष्टनाशनं पुंसां अष्टददातिः सिद्धिरिष्टसमष्टिश्च चन्द्रचूडालः। श्रीगणेशाय नमः। यमनियमाद्यङ्गयुते योगैर्यत्पादपङ्कजं द्रष्टुं प्रयतन्ति मुनिवर्यास्तमहं प्रणमामि चन्द्रचूडालम्। यमगर्वभञ्जनचणं नमतां सर्वेष्टदानधौरेयं शमदमसाधनसम्पल्लभ्यं प्रणमामि चन्द्रचूडालम्। यं द्रोणबिल्वमुख्यैः पूजयतां द्वारिमत्तमातङ्गाः कण्ठीलसन्ति विद्यास्तमहं प्रणमामि चन्द्रचूडालम्। नलिनभवपद्मनेत्रप्रमुखामर सेव्यमानपदपद्मं नतजनविद्यादानप्रवणं प्रणमामि चन्द्रचूडालम्। नुतिभिर्देववराणा मुखरीकृतमन्दिरद्वारं स्तुतमदिमवाक्तिभिः सततं प्रणमामि चन्द्रचूडालम्। जन्तोस्तव पादपूजनकरणात् करपद्मगाः पुमर्था स्युः मुरहरपूजितपादं तमहं प्रणमामि चन्द्रचूडालम्। चेतसि चिन्तयतां यत्पदपद्मं सत्वरं वक्त्रा निःसरति वात्सुधामातमहं प्रणमामि चन्द्रचूडालम्। नम्राज्ञानतमस्तति दूरीकरणाय नेत्रलक्ष्माद्यः धत्तेऽग्निचन्द्रसूर्यांस्तमहं प्रणमामि चन्द्रचूडालम्। अष्टकमेतत्पठतां स्पष्टतरं कष्टनाशनं पुंसां अष्टददातिः सिद्धिरिष्टसमष्टिश्च चन्द्रचूडालः। श्रीगणेशाय नमः। यमनियमाद्यङ्गयुतेर्योगैर्यत्पादपङ्कजं द्रष्टुं प्रयतन्ति मुनिवर्यास्तमहं प्रणमामि चन्द्रचूडालम्। यमगर्वभञ्जनचणं नमतां सर्वेष्टदानधौरेयं शमदमसाधनसम्पल्लभ्यं प्रणमामि चन्द्रचूडालम्। यं द्रोणबिल्वमुख्यैः पूजयतां द्वारिमत्तमातङ्गाः कण्ठीलसन्ति विद्यास्तमहं प्रणमामि चन्द्रचूडालम्। नलिनभवपद्मनेत्रप्रमुखामर सेव्यमानपदपद्मं नतजनविद्यादानप्रवणं प्रणमामि चन्द्रचूडालम्। नुतिभिर्देववराणा मुखरीकृतमन्दिरद्वारं स्तुतमदिमवाक्तिभिः सततं प्रणमामि चन्द्रचूडालम्।
जन्तोस्तव पादपूजन करणात् करपद्मगाः पुमर्था स्युः मुरहर पूजित पादं तमहं प्रणमामि चंद्रचूडालम् चेतसि चिन्तयतां यत्पदपद्मं सत्वरं वक्त्रा निस्सरति वाक्सुधामातमहं प्रणमामि चंद्रचूडालम् नम्राज्ञानतमस्तति दूरीकरणाय नेत्रलक्ष्माद्यः धत्तेऽग्निचन्द्रसूर्यांस्तमहं प्रणमामि चन्द्रचूडालम् अष्टकमे तत्पठतां स्पष्टतरं कष्टनाशनं पुंसाम् अष्टददातिः सिद्धिरिष्टसमष्टिश्च चन्द्रचूडालः श्रीगणेशाय नमः यमनियमाद्यङ्गयुतेर्योगैर्यत्पादपङ्कजं द्रष्टुं प्रयतन्ति मुनिवर्यास्तमहं प्रणमामि चन्द्रचूडालम् यमगर्वभञ्जनचणं नमतां सर्वेष्टदानधौरेयं शमदमसाधनसम्पल्लभ्यं प्रणमामि चन्द्रचूडालम् यं द्रोणबिल्वमुख्यैः पूजयतां द्वारिमत्तमातङ्गाः कण्ठीलसन्ति विद्यास्तमहम् प्रणमामि चन्द्रचूडालम् नलिनभवपद्मनेत्रप्रमुखामर सेव्यमानपदपद्मं नतजनविद्यादानप्रवणं प्रणमामि चन्द्रचूडालम् नुतिभिर्देववराणां मुखरीकृतमन्दिरद्वारम् स्तुतमदिमवाक्तिभिः सततं प्रणमामि चन्द्रचूडालम् जन्तोस्तव पादपूजनकरणात् करपद्मगाः पुमर्था स्युः मुरहर पूजित पादं तमहं प्रणमामि चन्द्रचूडालम् चेतसि चिन्तयतां यत्पदपद्मं सत्वरं वक्त्रा निस्सरति वाक्सुधामातमहं प्रणमामि चन्द्रचूडालम् नम्राज्ञानतमस्तति दूरीकरणाय नेत्रलक्ष्माद्यः धत्तेऽग्निचन्द्रसूर्यांस्तमहं प्रणमामि चन्द्रचूडालम् अष्टकमे तत्पठतां स्पष्टतरं कष्टनाशनं पुंसाम् अष्टददातिः सिद्धिरिष्टसमष्टिश्च चन्द्रचूडालः श्रीगणेशाय नमः यमनियमाद्यङ्गयुतेर्योगैर्यत्पादपङ्कजं द्रष्टुं प्रयतन्ति मुनिवर्यास्तमहं प्रणमामि चन्द्रचूडालम् यमगर्वभञ्जनचणं नमतां सर्वेष्टदानधौरेयं शमदमसाधनसम्पल्लभ्यं प्रणमामि चन्द्रचूडालम् यं द्रोणबिल्वमुख्यैः पूजयतां द्वारिमत्तमातङ्गाः कण्ठीलसन्ति विद्यास्तमहं प्रणमामि चन्द्रचूडालम् नलिनभवपद्मनेत्रप्रमुखामर सेव्यमानपदपद्मं
नतजन विद्यादान प्रवणम् प्रणमामि चंद्रचूडालम्। नुतिभिर्देववराणा मुखरीकृत मंदिरद्वारम् स्तुतमदिमवाक्तिभिः सततं प्रणमामि चंद्रचूडालम्। जन्तोस्तव पादपूजन करणात् करपद्मगाः पुमर्था स्युः मुरहर पूजित पादं तमहं प्रणमामि चंद्रचूडालम्। चेतसि चिन्तयतां यत्पदपद्मं सत्वरं वक्त्रा निस्सरति वात्सुधामातमहं प्रणमामि चंद्रचूडालम्। नम्राज्ञानतमस्तति दूरीकरणाय नेत्रलक्ष्माद्यः धत्तेऽग्निचन्द्रसूर्यांस्तमहं प्रणमामि चंद्रचूडालम्। अष्टकमे तत्पठतां स्पष्टतरं कष्टनाशनं पुंसा अष्टददातिः सिद्धिरिष्टसमष्टिश्च चन्द्रचूडालः। इति शृंगेरी श्रीजगद्गुरु श्रीसच्चिदानन्द शिवाभिनव नृसिंहभारती स्वामिभिः विरचितं श्रीचन्द्रचूडालाष्टकं सम्पूर्णम्।